विष्णवे नमः इत्यात्मानं परं ध्यायेद्ध्येयं षट्शक्तिभिर्युतम्। विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। हरिर्विदध्यान्मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे। दरारिचर्मासि गतेषु चापपाशान् दधानोऽष्टगुणोऽष्टबाहुः। जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावतु वामनो व्यात्रिविक्रमः सोऽवतु विश्वरूपः। दुर्गेष्वतव्याजिमुखादिषु प्रभुः पायान्नृसिंहोऽसुरयूथपारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतंश्च गर्भाः। रक्षत्वसो मे ध्वनियज्ञकल्पस्वदंष्ट्रयोन्नीतधरो वराहः। रामोद्रिकूटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजो माम्। मामुग्रधर्मादखिलात् प्रमादान्नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवात् हजाननो मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरजादशेषात्। धन्वन्तर्भगवान् पात्वपथ्याद्वन्द्वाद्भयादृषभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्ताद्बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवानप्रबोधा बुद्धस्तु पाषण्डगणात् प्रमादात्। कल्किः कलेः कालमलात् प्रपातु धर्मावनायोर्कृतावतारः। मां केशवो गदजा प्रातरव्याद्गोविन्द आसङ्गवमात्तवेणुः। नारायणः प्राह्ण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः। देवोपराह्णे मधुहोग्रधन्वा सायन्त्रिधामावतु माधवो माम्। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईश प्रत्यूष ईशोऽसि धरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमिभ्रमत्समन्ताद्भगवत्प्रयुक्तम्। दन्धग्धिदन्धग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः। गदेश निस्पर्श विनिस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजितप्रियासे। कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णयचूर्णजारेण। त्वं जातु धानः प्रमथ प्रेतमातृपिशाच विप्रग्रह घोरदृष्टेन। दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन्। त्वं तिग्मधारासि वरारिसैन्यमेष प्रयुक्तो मम छिन्दि छिन्दि। चक्षुंषि चर्मन् शतचन्द्रछादयद्विषामघोनां हर पापचक्षुषाम्। यन्नो भजं ग्रहेभ्यो भूत्केतुभ्यो नृभ्य एव च। सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो घेभ्य एव च। सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो ये मे श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्तोभश्चन्दोमयप्रभुः। रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनस्य वाहनम्। सर्वापद्भ्यो हरेर्नाम रूपजानायुधानि वः। बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः। यथा हि भगवानेव वस्तुतः सदसच्छयत्। सत्तेनानेन नः सर्वे यान्तु नाशमुपद्रवाः। यथैकात्म्यानुभावानां विकल्परहितस्वयम् भूषणायुधलिङ्गाख्या धत्ते शक्ते स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षु दिक्षूर्ध्वमधः समन्तादन्तर्बहिर्भगवान् नारसिंह।